तस्मै श्री गुरुवे नमः। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृतिभद्रायै नियताः प्रणतास्मताम्। श्री सूक्त। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमद्यां रस्तिनादप्रमोदिनीं श्रियं देवीमुपवये श्रीर्मा देवी जुषतां। कांसोस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपेतु मां देव सख कीर्तिश्च मणिना सह। प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासा मलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धिं च सर्वान् निर्णुद मे गृहात्। गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपवये श्रियम्। मनसः काममाकुतिं वाच सत्यमशीमहि। पशूनां रूपमन्यस्य मयि श्रीशयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासे मे कुले मातरं पद्ममालिनीम्। आपस्त्रजन्तु स्निग्धानि चिक्लितवस मे गृहे। नीचदेवीं मातरं श्रियं वासे मे कुले। आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यक्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। यशुचिप्रयतो रथमद्यां हस्तिनाद प्रमोदिनीं। यशुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहम्। सूक्तं पञ्चदशरचं च श्रीकाम सततं जपेत्। ॐ हिरण्यवर्णां सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं जातवेदो महावह। ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीजुषता। कासोस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं। चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां तां वृणे। आदित्यवर्णे तपसो द्विजातु वनस्पतिस्त्वं रक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मनिना सह। प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धिं च सर्वां निर्गुद मे गृहात्।
गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपभये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसने गृहे मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह आर्द्रां यक्कर्णीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह ताम आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रतेयं गामश्वं पुरुषानहं यशुचि प्रयतो पद्म उरु पद्माक्षि पद्म संभवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे वसि माता आयुष्मन्तं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसु धनम् इन्द्रो बृहस्पतिर्वरुणो धनमश्विनौ वैनतेय सोमं पिब सोमं प्रभृतवृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसुक्तजापिनां सरसि जनिलये सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे वैदमय्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां च धीमहि तन्नो लक्ष्मीः प्रचोदयात् विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्ममयि सन्निधस्व